भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवाग्गुंसस्तानुभिर्व्यासेमहि देवहितं जदायुः जतो यताः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देवसवितर्दुरितानि परासुव जदभद्रन्तन्न आसुव। ओम शांति शांति शांति। परमादरणीयाः परम पूज्याः परम श्रद्धेयाः प्रधानाचार्य महाभागाः समुपस्थिताः सर्वेपि अध्यापक बांधवाः संस्कृत रताः संस्कृत संस्कृत्यां रताः सर्वेपि छात्राः भ्रातरः भगिन्यश्च अद्य अस्माकं श्रीवर्तन्तु संस्कृत महाविद्यालयस्य विश्व संस्कृत महोत्सवः प्रचलति संस्कृत सप्ताहः प्रचलति बहवः प्रकल्पाः अत्र प्रचलन्ति यथा गतदिने अस्माभिः उपाकर्म श्रावणी प्रयोगः विहितः नूतन यज्ञोपवीतम् अस्माभिः सर्वैः धारितम् एवं आझादी अमृत महोत्सवः इत्यपि महोत्सवः सर्वकारैः उद्घोषितः अतएव संस्कृतदिनं विश्व संस्कृतदिनं सर्वकारैः उद्घोषितमस्ति संस्कृतस्य सप्ताहः अपि प्रचलति एतदर्थम् अद्य संस्कृतदिन महोत्सवाङ्गीभूतं मे मम भाषणं भविष्यति। वेदशास्त्रस्य उपरि मया किञ्चित् उच्यते तर्हि सावधानतया शृण्वन्तु भवन्तः इति मे अभिलाषा। अस्माभिः ज्ञायते विश्ववाङ्मयं बहु प्राचीनं विश्ववाङ्मयेषु प्राचीनतमं किम् अस्ति तर्हि विश्ववाङ्मये प्राचीनतमम् अस्माकं वेदाः सन्ति। समग्र विश्वस्य वाङ्मयम् अस्माभिः एकीक्रियते चेत् तेषु वाङ्मयेषु प्राचीनतमं वाङ्मयं किमस्ति तर्हि वेदाः अस्माकं प्राचीनवाङ्मयेषु प्राचीनग्रन्थेषु विश्व प्राचीनवाङ्मयेषु वेदाः एव सन्ति। अतएव वेदानाम् आविर्भावः
कस्मात् जातः, वेदाः केन विरचिताः इति अस्माकं मनसि पुनः पुनः प्रश्नः समुद्भवति। अतः एव तादृशानां सर्वेषां प्रश्नानां समाधानार्थम् अस्माभिः विचार्यते चेत् तर्हि प्राग् वेदास्तु अपौरुषेयाः सन्ति इति अस्माभिः ज्ञायते। ये वेदान्तिनः सन्ति तेपि आमनन्ति, ये मीमांसकाः सन्ति तेपि आमनन्ति, ये नैयायिकाः ये सन्ति तेपि आमनन्ति, वेदाः अपौरुषेयाः सन्ति। किन्तु ये आधुनिकाः सन्ति ते कथयन्ति वेदाः तु अपौरुषेयाः न सन्ति। कारणं ते तु किमपि न अङ्गीकुर्वन्ति, किमपि न स्वीकुर्वन्ति, किन्तु यानि यानि दर्शनानि सन्ति तानि सर्वाणि दर्शनानि नास्तिकदर्शनं विहाय तानि सर्वाणि दर्शनानि वेदाः अपौरुषेयाः सन्ति इति ते आमनन्ति। तर्हि के न आमनन्ति वेदाः अपौरुषेयाः न सन्ति इति? तर्हि ये बौद्धादयः जैनादयः तेषां यद्दर्शनमस्ति ते एव न स्वीकुर्वन्ति कि वेदाः अपौरुषेयाः सन्ति इति। किन्तु अस्माभिः तु स्वीक्रियते। अस्माभिः ईश्वरस्य प्रणिधानं स्वीक्रियते। ईश्वरः अस्ति इति अस्माभिः स्वीक्रियते। वयं सर्वे आस्तिकवादे रताः स्मः। अतः एव वयं सर्वे स्वीकुर्मः वेदाः अपौरुषेयाः एव सन्ति। नास्तिकानां तु मतं न कोऽपि वेदस्य कर्तारः, वेदस्य त्रयकर्तारः दुर्त भण्ड निशाचरः इति तैः उक्तमस्ति। तैः नाम चार्वाकादयैः। वेदस्य नोऽपि कर्तारः निशाचरैः दुर्तैः भण्डैः एभिः सर्वैः वेदानां रचना कृता वर्तते, किन्तु तत्तु अस्माभिः न स्वीक्रियते। अस्माभिः तु ईश्वरस्य अस्तित्वम् अस्ति इति स्वीक्रियते। वयं सर्वे आस्तिकाः स्मः इति हेतोः कदापि तादृशम् अपौरुषेयाः वेदाः एव अस्माभिः स्वीक्रियते। अधुना वेदस्य उत्पत्तिर्विषये किञ्चित् विचार्यते। तर्हि प्राक्तु अस्य महाभूतस्य निःश्वसिताः इमे चत्वारो वेदाः ऋग् यजुः साम अथर्वणाङ्गिनश्च इति तु प्रतिपादितम् अस्ति। महाभूतस्य साक्षात् स्वयं परब्रह्मणः ईश्वरेण इमे वेदाः निःश्वासिताः आदिपुरुषेण आदिनारायणेन स्वयं। अत एव उच्यते वेदो नारायणो साक्षात्, वेदो नारायणो हरिः इति। नारायण निःश्वासिताः इमे चत्वारो वेदाः पुनः परब्रह्मणेन इमे वेदाः ब्रह्माणं प्रति प्रदत्ताः। चतुर्मुखो ब्रह्मा अस्माभिः ज्ञायते। पूर्वे ऋग्वेदाय नमः। पूर्व एकमुखात् ऋग्वेदस्य उच्चारणं, द्वितीयमुखात् यजुर्वेदस्य उच्चारणं, तृतीयमुखात् सामवेदस्य उच्चारणं, चतुर्थमुखात् अथर्ववेदस्य उच्चारणं। चतुर्मुखैः ब्रह्मणैः वेदानाम् उच्चारः कृतः इति। अत एव परब्रह्मणः सकाशात्, ईश्वरस्य सकाशात् साक्षात् निःश्वासित भूत
ईश्वरस्य साक्षात् वेदाः ब्रह्माणं प्रति प्राप्ताः गताः। तदनन्तरं ब्रह्मणसकाशात् कुत्र गताः इमे वेदाः? ब्रह्मणसकाशात् अग्निवायुसूर्येभ्यः दुदूह यज्ञकर्मार्थम् अग्नि समीपे, वायु समीपे, सूर्य समीपे एवं अंगिरा समीपे यत् सृष्टेः प्राग ब्रह्मण शरीरात् ब्रह्मणा स्वयं अग्नेः उत्पत्ति कृता, वायोः उत्पत्ति कृता, सूर्यस्य उत्पत्ति कृता, अंगिरस उत्पत्ति कृता। अतएव ब्रह्मणा स्वयं तेभ्यः सर्वेभ्यः अग्निवायुसूर्येभ्यः इमे वेदाः प्रदत्ताः सन्ति। तस्मात् वेदाः कुत्र गताः? अग्निवायुसूर्येभ्यः सकाशात् इमे वेदाः ऋषेः दर्शनात् समागताः। अतएव उच्यते ऋषिर्दर्शनात् स्तोमान् ददर्श। ऋषेः परम पूतैः स्वतपोभिः इमे वेदाः समाधिभाषायां ऋषेः दृष्टाः। अतएव उच्यते ऋषिर्दर्शनात्। तदनन्तरं वेदस्य स्वरूपम् एकमासीत्, ऋग्वेदस्वरूपमासीत् इत्यपि उच्यते। अतएव बहु दुर्बोधाः वेदाः जाताः। मानवानां मतिः तु श्रीमद्भागवतेऽपि आयाति, मानवानां मतिः तु अल्पमति सञ्जाता मानवाः दुर्बोधाः दुरुहाः इमे वेदाः जाताः इति हेतो श्रीकृष्ण द्वैपायन व्यासेन वेदानां विभाजनं कृतम्। एकैव वेदः बहुक्लिष्ट बहुकठिनं वेदत्वात् अनेन व्यासेन वेदानां विभाजनं कृतम् एवं परिमार्जनम् एवं संकलनं व्यासेन कृतमस्ति इति हेतो तस्य नाम वेदव्यास इति संजात। 28 व्यासाः जाताः सन्ति, तेषु वेदव्यासः एकः एव जातोऽस्ति। येन 18 पुराणानां रचना कृता वर्तते एवं भाष्यमपि कृतमस्ति वर्तते। अनेन व्यासेन स्वशिष्येभ्यः ऋग्वेदस्य यत्र ज्ञानकाण्डं ऋग्वेदे स्थापितम्, कर्मकाण्डं यजुर्वेदे स्थापितम्, उपासनाकाण्डं सामवेदे स्थापितम् एवं अन्यत् सर्वम् अथर्ववेदे स्थापितम्। अतएव संकलनं समीचीनरीत्या सम्यक् प्रकारेण अनेन वेदव्यासेन तस्य विभाजनं कृतमस्ति। अधुना वेदव्यासात् सकाशात् इमे वेदाः कुत्र गताः? पुनः प्रश्न संजायते। तर्हि वेदव्यासानाम् आश्रमे बहवः शिष्याः अपठन्, तैः सर्वैः शिष्यैः वेदव्याससकाशात् इमे वेदाः पठिताः। यथा ऋग्वेदः पैलः, यजुर्वेदः वैशम्पायनः, सामवेदः जैमिनी, अथर्ववेदः सुमन्तु इति एतेषां सर्वेषां शिष्याणां सकाशात् इमे वेदाः समागताः। तदनन्तरं शिष्यप्रशिष्येभ्यः गुरुपरम्परा प्रारब्धा। एवमेव अनेन प्रकारेण वेदाः अस्माकं समीपे अधुना पर्यन्तं जीविताः सन्ति, आगताः सन्ति। अतएव वेदस्य इयं परम्परा वर्तते
कोऽपि उच्यते चेत् वेदस्य का परंपरा, तर्हि भवद्भिः एवम् अवश्यमेव अवधेयम् इयमेव संपूर्ण ईश्वर परब्रह्मणः सकाशात् इमे वेदाः अस्माकं समीपे समागताः सन्ति, न सामान्याः वेदाः। एतेषां सर्वेषां वेदानाम् एव अंतर्भवति सर्वा विद्या, सर्वं शास्त्रम्। अतएव उच्यते वेदयोनित्वात्। सर्वेषां शास्त्राणाम् उत्पत्तिः, सर्वासां विद्यानाम् उत्पत्तिः वेदे एव संजायते। एते वेदाः सन्ति। अतएव अस्माभिः वेदपरम्परा अधुना ज्ञाता। अधुना वेदस्य अर्थः कः? कोऽर्थः वेदस्य? तर्हि वेदस्य अर्थ विचारणावसरे विद् धातुतः वेदः समुत्पन्नः। विद् ज्ञाने, विद् सत्तायां, विदन्ति, वेद्यन्ते, विद्यन्ते अनेन इति वेदाः। विद् ज्ञाने, विद् सत्तायां, विद् ज्ञाने अर्थात् घञ् प्रत्यये कृते वेद शब्दः समुत्पन्नो भवति। वेद शब्दस्य अर्थः ज्ञानम् इति। कीदृशं ज्ञानं? कीदृशं ज्ञानमस्ति? तर्हि ईश्वरीय ज्ञानं वेदस्य वर्तते। ब्रह्मणः स्वयं सकाशात् ब्रह्मणः ज्ञानं वेदस्य वर्तते इति। वेदस्य प्रतिपादकाः विषयाः के सन्ति? तर्हि ब्रह्मपदि प्रतिपादकाः विषयाः वेदस्य एव सन्ति। कोऽपि कथयति चेत् वेदे किं लिखितमस्ति? ब्रह्मणः वर्णनं लिखितमस्ति। सर्वासु विद्यासु सर्वासां विद्यानां वर्णनं वेदे वर्णितमस्ति। सर्वेषां शास्त्राणां वर्णनं वेदे वर्णितमस्ति। अधुना वेदशब्दस्य अस्माभिः अर्थः अपि ज्ञातः। अधुना वेदस्य स्वरूपं किमस्ति इति विचार्यते चेत् तर्हि प्राक् तु अस्माभिः ऋग्वेदस्वरूपम् अस्माभिः उच्यते। यथा लिखितमस्ति, ऋग्वेदश्वेतवर्णस्यात् द्विभुजो रासभाननः अक्षमालायुतः सौम्य प्रीतश्चाध्ययनोद्यतः। तादृशः ऋग्वेदस्य स्वरूपम् अस्माकं समीपे ऋषिभिः स्थापितम् अस्ति। यथा ऋग्वेदः श्वेतवर्णः स्यात्। ऋग्वेदस्य वर्णः कः? तर्हि श्वेतवर्णः। ऋग्वेदस्य हस्ताः कियत् परिमिताः हस्ताः सन्ति? तर्हि ऋग्वेदस्य हस्तौ द्वौ स्तः। कीदृशमाननं? मुखं कीदृशं ऋग्वेदस्य? तर्हि ऋग्वेदस्य मुखं रासभाननः। अस्य ऋग्वेदस्य मुखं रासपसदृशं मुखमस्ति। अक्षमाला युतः सौम्यः प्रीतः अध्ययनोद्यतः। यथा ऋग्वेदस्य अस्माभिः दर्शनं क्रियते स्वरूपस्य, तदा अध्ययनो रतः। सर्वथा अयं ऋग्वेदः अध्ययनरतो वर्तते। अधुना ऋग्वेदे किमस्ति? प्रागेव मया उक्तमस्ति, ऋग्वेदे तु सम्पूर्णज्ञानं ऋग्वेदे प्रतिपादितमस्ति। देवानां स्तुतिः, देवतानाम् आवाहनमन्त्राः, यथा अग्निसूक्तं प्रागेव आयाति। अग्निसूक्तम् अग्निमीले पुरोहितं यज्ञस्य देव ऋत्विजं होतारं रत्नधातमम् इति प्रथमो मन्त्रः ऋग्वेदस्य। अग्निसूक्तम् एव प्रारम्भे एव अग्निसूक्तम् अत्र ऋग्वेदे प्रतिपादितमस्ति।
एवं ये मंत्राः सन्ति तेषां सर्वेषां मंत्राणां परिचयः अपि वर्तते। केन प्रकारेण परिचयः वर्तते तर्हि विनियोगोऽपि वर्तते। सर्वेषां मंत्राणां विनियोगे परिचयादिकं सर्वं प्रतिपादितमस्ति। यदा अस्माभिः सन्ध्यावन्दनं क्रियते तस्मिन् अवसरे गायत्रीमन्त्रस्य विनियोगः क्रियते। ओम तत्सवितुरित्यस्य प्रजापति ऋषिः, अनुष्टुप् छन्दः, गायत्री छन्दः, सूर्यो देवता, प्राणायामे विनियोगः। तत्सवितुरित्यस्य विश्वामित्र ऋषिः, विश्वामित्रेण अस्य मंत्रस्य दर्शनं कृतमस्ति। अतएव विश्वामित्र ऋषिः गायत्री छन्दः, कः छन्दः, किं छन्दः, गायत्री छन्दः, गायत्री छन्दः। एवं को देवता, सूर्यो देवता, प्राणायामे विनियोगः। अतएव कस्य मंत्रस्य कस्य प्रयोगः, कुत्र तस्य मंत्रस्य प्रयोगः कर्तव्यः इत्यपि अत्र सर्वं प्रतिपादितम् अस्ति। अतएव वैज्ञानिकं सर्वमस्ति वेदे इति लिखितमस्ति, विज्ञानमस्ति। अधुना अग्निमीले पुरोहितं यज्ञस्य देव मृत्विजम् होतारं रत्नधातमम्। अत्र पुरोहितः कथयति, पुरोहितः पुरः हितं करोति इति पुरोहितः। कस्य, यजमानस्य। यजमानस्य सदा सर्वथा हितमेव विचारयति। तादृशः अग्रे हितं किम् अस्य यजमानस्य इति विचारयति चेत् स्वयं पुरुषः, स्वयं पुरोहितः। अतएव अग्निम ईले पुरोहितम्। पुरोहितः कथयति अहम् अग्निम् आह्वयामि। आह्वानमन्त्राः, स्तुतिप्रकारमन्त्राः बह्व्यः स्तुत्यः अस्मिन् वेदे, ऋग्वेदे सन्ति। बह्व्यः, न एका किन्तु बह्व्यः स्तुत्यः अस्मिन् वेदे सन्ति। अतएव कथयति अयं ऋग्वेदः, अयं पुरोहितः अहम् अग्निम् आह्वयामि। एवं कथयति। कः, कीदृशी अग्नि, तर्हि तादृशी अग्नि या अग्नि यजमानस्य कल्याणं करोति। हविर्नयति। अग्निन्दूतं पुरोदधे हव्यवा हमुपब्रुवे देवान् आसादयादिह। अग्निन्दूतं पुरोदधे, अग्निस्तु दूत वर्तते। किं करोति अग्नि, कथं दूतः इति अस्माभिः उच्यते। तर्हि हविर्नयति। आकाशे देवता सकाशात् अस्माभिः आहुतिर्गृह्यते। एवं मंत्रस्य उच्चारणं कृत्वा तद्देवताम् उद्दिश्य यः दीयते हविः, यद् दीयते आहुति, या दीयते आहुति, ताः सर्वाः आहुतयः अग्निं नयति। कुत्र, तर्हि देवसकाशात्। देवम् उद्दिश्य देवता द्रव्यां त्यागः इति तु यज्ञस्य व्याख्या वर्तते। अधुना होतारं रत्नधातमम्। यज्ञफलं किं, यज्ञस्य फलं किम् अस्ति, तर्हि रत्नसदृशं। तादृशं रत्नसदृशं यत् फलं तत् फलं वयं प्राप्स्यामः। केन कारणेन, अग्नेः परिसेवा, अग्नेः परिचर्या करणेन यज्ञस्य अवश्यमेव फलं वयं प्राप्नुमः इति अत्र प्रथममन्त्रे एव अग्नेः प्रार्थना स्तुति कृता वर्तते। अत एव उच्यते यत् ऋग्वेदस्तु प्रार्थनारूपो वर्तते।
ऋग्वेदस्तु स्तुति रूपो वर्तते। बह्व्या देवतानाम् अत्र स्तुत्यः सन्ति। अधुना यजुर्वेदस्य अस्माभिः किञ्चित् विचार्यते चेत् तर्हि यजुर्वेदस्य स्वरूपं किमस्ति? अजास्य पीतवर्णस्यात् यजुर्वेदोक्षसूत्रधृक् वामे कुलिशपाणिस्तु भूतिदो मङ्गलप्रदः। यजुर्वेदस्य शाखाद्वयम् अस्माभिः अत्र पठ्यते। एकास्तु शुक्लयजुर्वेदस्य शाखा, मध्यन्दिनी शाखा एवं द्वितीया काण्व तैत्तिरीय बभ्य शतशाखा अध्वर्युशाखा शतशाखाः आसन्। ऋग्वेदस्यपि बभ्यः शाखाः आसन् बाष्कलादयः। अतः एव किन्तु अस्माकं दुर्भाग्यमस्ति यत् बभ्यः शाखानां नाशो जातः। लुप्ता प्रायः सर्वा शाखा। किमर्थं? कारणम् अध्ययनार्थम् उद्युक्ताः न भवन्ति विप्राः। इयं विद्या तु ब्रह्मविद्या वर्तते। इयं विद्या तु ब्राह्मणानां केवलम् एव विद्या वर्तते, न सर्वेषां कृते इयं विद्या वर्तते। द्रोणाचार्येण उक्तं यत् अहं केवलं ब्राह्मणेभ्यः एवं क्षत्रियेभ्यः मम विद्यां यच्छामि, दास्यामि वा। किमर्थम् एवम् उक्तं? कर्णः शूद्रः आसीत्, दासीपुत्रः आसीत्, अतः एव नोक्तं नैव अहं दासीपुत्रेभ्यः शूद्रेभ्यः एवम् अन्यवर्णेभ्यः इयं विद्या नैव दास्यामि। तादृशी परम्परा अद्यावधि प्रचलति। किन्तु अधुना तु आधुनिकयुगः वर्तते। सर्वेपि वेदमन्त्राः पठन्ति, सर्वेपि वेदमन्त्राः जानन्ति, वेदे किमस्ति इत्यपि ते न जानन्ति। एवम् अनेन प्रकारेण विकृत्यादयः मन्त्राः ते पठन्ति, किन्तु तेषामपि विपरीतं परिणामम् आगच्छति। अतः एव शुद्धतया वेदाध्ययनं सर्वं गुरुवर्ध्यनपूर्वकम्। वेदाध्ययनं सर्वं गुरोः सकाशात् एव वेदाध्ययनं कर्तव्यं। गुरोः विना गुरो वेदाध्ययनं नैव कर्तव्यम् इत्यपि प्रतिपादितमस्ति। अधुना यजुर्वेदस्य स्वरूपम् अस्माभिः विचार्यते चेत् अजास्य आस्य इति मुखम्। अज नाम लौकिकभाषायां गुर्जरभाषायां बक्री इति उच्यते। अजास्य पीतवर्णस्यात्। अजमुखम पीतवर्ण यजुर्वेदोक्षसूत्र दृक्। यजुर्वेदेन अक्षसूत्र अक्षमाला धृतास्ति। वामे कुलिशपाणिस्तु। वामहस्ते कुलिशपाणि। भूतिदो मंगलप्रदः। भूतिदायकः मंगलकर्ता अयं यजुर्वेदः वर्तते। भूतिदः किमर्थम्? अस्माभिः कर्मकाण्डे गम्यते 1200 रूप्यकाणि अपेक्षते एकदिनस्य। अतः एव भूतिदः। मंगलप्रदः किमर्थं? पूर्णाहुति जाता, सर्वेपि अध्वर्यवः सर्वेपि ऋत्विजः आनन्दिताः भवन्ति। अधुना भूतिरागमिष्यति। भस्मतिलकं कृत्वा दक्षिणायाः अस्माभिः तत्र दक्षिणायाः एव आशा क्रियते, दक्षिणा प्राप्ता भविष्यति। अतः एव भूतिदो मंगलप्रदः भूतिदः। अनेन प्रकारेण अस्य स्वरूपमस्ति। मया परागे उक्तमस्ति अध्वर्यु शतशाखाः। शतपथब्राह्मणम् अस्य ग्रन्थस्य ब्राह्मणम्। ईशावास्योपनिषत् अस्य वेदस्य उपनिषत्। एवं सूत्रं तर्हि सूत्रग्रन्थः तु पारास्करगृह्यसूत्रम् इति सूत्रग्रन्थमस्ति। अनेन प्रकारेण अस्माकं सविधे वेदवाङ्मयं बहु समृद्धं वेदवाङ्मयमस्ति। वयं सर्वे भाग्यशालिनः स्मः। कारणम् अस्माकं समीपे तु बहु समृद्धं वेदवाङ्मयमस्ति। धर्मं चर, सत्यं वद, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, के शिक्षयन्ति? वेदाः एव शिक्षयन्ति। अतः एव प्राक्
अस्मिन् अस्य यजुर्वेदस्य प्रथममन्त्रः अस्माभिः उच्चार्यते। तस्योपरि किञ्चित् अधुना आझादी अमृत महोत्सवः प्रचलति। अतः राष्ट्रभावना कीदृशी अस्मिन् वेदे वर्तते इत्यपि किञ्चित् निवेदयामि। हरिः ओम्। ईघत्वोर्जयत्वाब्बायवस्तदेवो वाः सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमज्ञा इंद्राय भागं प्रजावतीरनमीवा अयक्ष्मामा वस्तेन ईदमागसगुंसो ध्रुवा अस्मिन् गौपतौ स्यादबभिर्जजमानस्य पशून् पाहि। अस्य मन्त्रब्राह्मणयोर्वेदनामधेयं ब्राह्मणस्य शतपथब्राह्मणस्य प्रथममन्त्रः व्रतमुपैख्यानन्तरेण हवनीयं जगारेह पत्यन् इति तु प्रथमो मन्त्र वर्तते। अध्वर्यु व्रताचरणं करोति, व्रतस्य आचरणं करोति। पुनः पुनः उदकस्पर्शः एवं इदमहम् अमृतात् सत्यमुपैमि, सत्यस्य पालनं करोमि इति तत्र प्रतिज्ञा करोति अध्वर्युः। अहं व्रतस्य पालनं करिष्यामि, मेध्यो भूत्वा पवित्रो भूत्वा अहम् अस्य उदकस्य स्पर्शं करिष्यामि एवं व्रतस्य आचरणं करिष्यामि। किमर्थम्? अनृतात् सत्यमुपैमि, सत्यस्य आचरणं करिष्यामि, सत्यस्य पालनं करिष्यामि एवं व्रतधारणं करिष्यामि। तादृशः सत्सङ्कल्पयुक्तः अध्वर्युः प्रतिपादितोऽस्ति। प्रथममन्त्रः उक्तः दर्शपौर्णमास इष्टेः मन्त्रः वर्तते। अस्माभिः कदापि सम्पूर्णजीवने दर्शपौर्णमास इष्टे न विलोकिता, एतद् अस्माकं दुर्भाग्यम्। अस्माभिः इष्टेः दर्शपौर्णमास इष्टेः नाम श्रुतं, किन्तु कदापि अस्याः इष्टेः दर्शनं कदापि न कृतम्। अस्माकं दुर्भाग्यम्। अधुना अस्य मन्त्रस्य उपरि किञ्चित् विचार्यते चेत् तर्हि विषयत्वा ऊर्जेत्वा अत्र सम्बोधनो वर्तते यत् हे शाखा, हे शाखा इति सम्बोधनं। हे शाखा, कस्य शाखा? तर्हि पलासस्य शाखा। कस्य शाखा? पलासस्य शाखा। हे पलासस्य शाखा, अहं त्वां छिनद्मि। किमर्थमिति चेत् छेदनस्य कारणं किं? तर्हि वृष्ट्यै विलोक्यताम्। अध्वर्योः कीदृशी उदारभावना वर्तते। वृष्टि नो चेत् किं भविष्यति? अन्नादिकं किमपि प्राप्तं न भविष्यति, जीवनमेव अस्माकं न भविष्यति यदि वृष्टिर्नो चेत्। अत एव कथयति अध्वर्यु, अहं त्वां छिनद्मि। किमर्थम्? ऊर्जायै, वृष्ट्यै, धान्यार्थम् अहं त्वां छिनद्मि। तदनन्तरम् अयम् अध्वर्युः कथयति, हे गोवत्साः, शीघ्रमेव अत्र गोसेवा अस्मिन् मन्त्रे प्रतिपादिता अस्ति। मया प्रति मासं लिख्यते गावो विश्वस्य मातरः। अत एव यजुर्वेदस्य प्रथममेव मन्त्रे गोसेवा प्रतिपादिता अस्ति। हे वत्साः, भवन्तः सर्वे वायुदेवता स्वरूपाः। अत एव इतस्ततः कूर्दनम्, इतस्ततः भ्रमणं भवन्तः सर्वे कुर्वन्तु। हे गावः, तृणं सस्यं हरितवर्णम् अत्र बहु वर्तते, त्वं सानन्देन चरन्तु इति अत्र गोसेवा प्रथममन्त्रे एव प्रतिपादिता अस्ति। अत एव अस्माभिः उच्यते गावो विश्वस्य मातरः। तदनन्तरं हे अहिंस्याः गावः, अज्ञा, त्वं तु अज्ञा, कोऽपि हिंसा कर्तुं समर्थाः न भवन्ति। तादृश्याः हे गावः,
त्वम् असि। तदनन्तरं तव दुग्धम् इन्द्रस्य भागरूपेण त्वं स्थापय। इन्द्रः तु अस्माकं वृष्टिदाता वर्तते। वर्षा कर्णस्य देवः इन्द्रः एव वर्तते। अतएव वृष्ट्यर्थं हे सखा अहं त्वं चिनद्मि। अतएव इन्द्रेभ्यः किं देयम्? इन्द्रेभ्यः हे गाव त्वं दुग्धं देहि। एवं जजमानस्य पशून् पाहि। गोदः एवं यजमानस्य ये पशवः सन्ति तेषां सर्वेषां पशूनां हे इन्द्र त्वं रक्षां कुरु इति। अनेन प्रकारेण अस्य मन्त्रस्य भावार्थो विद्यते। एवं अस्य वेदस्य बहु प्रसिद्धं ज्ञानप्रचुरम् उपनिषदपि वर्तते। दशोपनिषद् वर्तते, अस्माभिः ज्ञायते। ईश कठ केन मुण्ड मण्डुक्य तित्तिरि बृहदारण्यकम् अनेन प्रकारेण ऐतरेयं बृहदारण्यकम् उपनिषदं दश। तत्र प्रथमा उपनिषत् ईशोपनिषद्। यथा उक्तमस्ति प्रथममेव मन्त्रे ज्ञानप्रचुरं सर्वे पठन्ति, सर्वेपि आनन्दिताः भवन्ति। हरिः ओम्। ईशावास्यमेदग्गो सर्वं यत्किञ्च जगत्याञ्जगत तेन त्यक्तेन भुञ्जीधामाग्रेदाः कस्यास्विद्धनम्। अन्ते च वायुरनिलममृतमथेदं भस्मान्तं शरीरं। क्रतो स्मर, क्लिबे स्मर, क्रतं स्मर, अग्नेनय सुभदाराय अस्मान् विश्वानि देव यूनानि विद्वान् जुयोद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विदेम। ओम खं ब्रह्म। किं प्रतिपादितमस्ति? भस्मान्तं शरीरम्। ईशावास्यमिदं सर्वं यत् किंच जगत्यां जगत् अस्मिन् जगत् यत् किमपि दरिदृश्यते तत्सर्वं ईश्वरस्यैव वर्तते। अतः तेन त्यक्तेन भुञ्जीथाः। त्यागीने भोगवी जाणो એવું આવે છે ને ગુજરાતીમાં પ્રાર્થનામાં। તેન ત્યક્તેન ભુંજીથાઃ મા ગ્રેધઃ કસ્યચિદ ધનમ। કોઈનું પડાવી ન લો। ન કસ્યાપી ધનમ અપહર્તવ્યમ ન ગ્રહણીયમ। एवं भस्मान्तं शरीरं। कारणं किम्? इदं शरीरं भस्मान्तं। बहु ईर्ष्या अस्माभिः क्रियते, बहु द्वेषः क्रियते। हाँ, बहु अस्माभिः छलकपटादिकं कापट्यादिकं सर्वं क्रियते, किन्तु अस्माभिः न ज्ञायते उपनिषदि किं प्रतिपादितं। भस्मान्तं शरीरम्। इदं शरीरं भस्मान्तं भविष्यति। अतएव क्रतो स्मर, क्लिबे स्मर। यत्किमपि असत्यादिकम् आचरितं तस्य स्मरणं कुरु। यत्किमपि पापं कृतं तस्य स्मरणं कुरु। हे अग्ने नयसुपथाराय। हाँ, इति तु अन्तिमं यदा अन्त्येष्टि आयाति तस्मिन् अवसरे बहवः विद्वांसः विप्राः वदन्ति, किन्तु तत्तु सततम् एवमेव चिन्तनीयं। तेनैव अस्माकं जीवनं सम्यक् भविष्यति। तेनैव अस्माकं जीवनं पापरहितं दोषरहितं भविष्यति। ओम खं ब्रह्म। अन्ते ओम खं ब्रह्म। सर्वं खं ब्रह्म भविष्यति। अनेन प्रकारेण अधुना आजादी अमृत महोत्सवः प्रचलति। आजादी का अमृत महोत्सव 75। अतएव अस्मिन् वेदे राष्ट्रसूक्तमपि अस्ति 10th अर्थे तस्त राष्ट्रदा राष्ट्रं मे दत्त स्वाहार्थे तस्त राष्ट्रदा राष्ट्रं मे दत्त स्वाहा मान्दास्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा भासास्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा सक्वरीस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा जनभृतस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा। हे राष्ट्रं सर्वं मां प्रयच्छ।
ऐश्वर्यादिकं सर्वं त्वं प्रयच्छ। एवं आप ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि जायता महाराष्ट्रे राजन्याः सूरैगभ्यो दिव्याधि महारथो जायतान् तौग्रीदेनुर्वोडानड्वासनासु सप्तिः वरन्दिर्योगा जिष्णोरवेष्टाः सभेयो जुवास्य जजमानस्य वीरो जायतान् निकामे निकामे नः पर्जन्यवरेखतु फलवत्यो न ओघदयः पच्यन्ताञ्जोगक्षेमो नः कल्पताम्। किं प्रतिपादितं राष्ट्रसूक्तमिदम् इदं सूक्तं राष्ट्रसूक्तं वर्तते। आ ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि जायतां मा राष्ट्रे। मम राष्ट्रे ब्राह्मणाः दीनाः हीनाः म्लानाः एतादृशाः मा भवन्तु, किन्तु कीदृशाः ब्राह्मणाः भवन्तु तर्हि ब्रह्मवर्चसि जायतां मा राष्ट्रे। मम राष्ट्रे ब्रह्मवर्चस्विनः राष्ट्रे ब्राह्मणाः भवन्तु, तेजस्विनः भवन्तु। एकेनैव ब्राह्मणेन भगवतः विष्णोः वक्षस्थले लत्ताप्रहारः कृतः, तादृशी ब्राह्मणानां सविधे शक्ति वर्तते। एकेनैव ब्राह्मणेन वारत्रयम् आचम्य समुद्रस्य शोषणं कृतम्। एकेनैव ब्राह्मणेन इयं पृथ्वी 21 वार नक्षत्रीकृता। ब्राह्मणस्य शक्तिः सामान्या नास्ति। ब्रह्मवर्चसि ब्राह्मणो ब्रह्मवर्चसि जायतां। मम राष्ट्रे ब्राह्मणाः सर्वे ब्रह्मवर्चस्विनः भवन्तु, उत्पन्नाः भवन्तु। सूर इषभ्यो राजन्यः कीदृशाः भवन्तु, क्षत्रियाः कीदृशाः भवन्तु तर्हि सूरवीराः। क्षत्रियाः यदि शस्त्रग्रहणं न करिष्यन्ति, क्षत्रियाः युद्धं न करिष्यन्ति, तदा तु राष्ट्रस्य रक्षणं के करिष्यन्ति। वयं सर्वे राष्ट्रे सानन्देन गृहे राष्ट्रे देशे ग्रामे सर्वत्रैव सानन्देन वयं सर्वे सुप्ताः स्मः। तर्हि तस्य कारणं सूराः क्षत्रियाः सैनिकाः सीमायां ते जागृताः भवन्ति, रक्षकाः ते सर्वे रक्षणं कुर्वन्ति देशस्य। एतदर्थं वयं सर्वे अत्र सुप्ताः स्मः सानन्देन गृहे। रक्षापुरुषाः रात्रौ भ्रमन्ति क्षत्रियाः, अत एव वयं सानन्देन गृहे निद्रां गृह्णामः, अन्यथा तु निद्राग्रहणं कदापि वयं न करिष्यामः। सूराः भवन्तु, वीराः भवन्तु। अनेन प्रकारेण अस्माकं स्त्रियः अपि सुपुत्रयुक्ताः भवन्तु, एवं युवा अपि दृष्टाः बलिष्ठाः भवन्तु। राष्ट्रे सर्वत्रैव वृष्टिर्भवतु, सर्वेषां जनानां प्राणिमात्राणां योगक्षेम समीचीनरीत्या वहन्तु इति प्रचलन्तु इति तु राष्ट्रीय बृहद् भावना अस्मिन् राष्ट्रसूक्ते मन्त्रे प्रतिपादितमस्ति। एवमपि अस्मिन् वेदे एव उक्तमस्ति, वयं राष्ट्रे जागृयां पुरोहिता। राष्ट्रार्थम् अस्माकम् उपरि बहु उत्तरदायित्वमस्ति। केवलं निद्राग्रहणार्थम् अस्माकं जन्म नास्ति, केवलं भक्षणार्थम् अस्माकं जन्म नास्ति, किन्तु जागरणार्थं सर्वैः ब्राह्मणैः राष्ट्रे जागरणं कर्तव्यं। शास्त्राणाम् अवलोकनं, शास्त्राणां पठनं, भूरि परिश्रमादिकं कृत्वा शास्त्राणाम् अध्ययनम् अस्माभिः कर्तव्यं। जागरूकैर्भाव्यम् अस्माभिः। वयं राष्ट्रे जागृयाम पुरोहिताः इत्यपि प्रतिपादितमस्ति। अधुना वेदद्वयं सम्पन्नं। तृतीयवेदस्य अस्माभिः विचारः क्रियते। तृतीयवेदस्तु गान्धर्ववेदः सामवेदः इति उच्यते। सामवेदः सङ्गीतप्रधानो वेदः वर्तते। सङ्गीतस्य या विद्या सा सर्वापि विद्याः अस्मात् वेदात् एव निर्गताः सन्ति। यथा तस्य सामवेदस्य यथा उक्तमस्ति, सहस्र शाखाः सामवेदस्य।
सामवेदस्य सहस्रशाखाः आसन्, किन्तु मया प्रागेव उक्तं बह्व्यः लुप्ताः जाताः सन्ति। अधुना तस्य स्वरूपं किं? नीलोत्पलदलाभासो सामवेदो हयाननः अक्षमालान्वितो दक्षे वामे कम्बूधरस्मृतः। नीलोत्पलदलाभासः, नीलोत्पलदलाभासः अयं सामवेदो वर्तते। अर्थात् कमलस्य वर्णः तादृशवर्णयुक्तोऽयं वेदः सामवेदो वर्तते। कीदृशम् आननं, कीदृशं मुखं? तर्हि हयाननं, हयसदृशम्, अश्वसदृशम्। अक्षमालान्वितो दक्षे वामे कम्बुधरा स्मृतः। वामे कम्बुधरः, कम्बु नाम शङ्खम् एवम् अक्षमालायुतो तादृशः सामवेदो वर्तते। सहस्रशाखा सामताण्ड्यादि ब्राह्मणयुक्तोऽयं वेदः वर्तते। तत्र अस्य सामवेदस्य प्रथममन्त्रः कः? तर्हि अग्नेः एव। अग्न आयाहि वीतये गृहाणो हव्यदातये निहोता सत्सि बर्हिषि। अग्न आयाहि वीतये, अग्नि कीदृशः? तर्हि प्रकाशयुक्तः ज्ञानदाता अग्नि वर्तते। प्रकाशः आयाति तदा अंधकारस्य स्वयमेव नाशो भवति। अग्न आयाहि वीतये, सर्वव्यापकः अग्निदेवः, सर्वत्रैव अग्नि वर्तते। अस्माकं शरीरेपि अग्नि वर्तते, जठराग्नि, समुद्रेपि अग्नि वर्तते, वड्वाग्नि। सर्वत्रैव अग्नेः स्वरूपम् अस्माभिः विलोक्यते। किं करोति? तर्हि हविवहनम्। अग्न आयाहि वीतये गृहाणो हव्यदातये, हवेः वहनं त्वं कुरु। या हवि अस्माभिः प्रदत्ता। निहोता सत्सि बर्हिषि, वयं सर्वे त्वाम् अस्मिन् यज्ञे आह्वयामः। हे अग्नि त्वम् आगच्छ। अग्नि विना तु यज्ञः भवितुं नार्हति। अग्नि तु अपेक्षते एव। विना अग्निं कथं वयं यज्ञं कुर्मः? अत एव अग्नेः आवाहनं सर्वत्रैव प्रतिपादितमस्ति। अग्नेः महत्त्वं बहु वर्तते। अस्माकं बाल्यकाले अस्माकं गुरवः यज्ञोपवीतसंस्कारः दीयते। गुरवः यच्छन्ति, तस्मिन् समये अग्नेः परिचर्यां प्रतिदिनं त्वं कुरु इति आदिशति। वयं बाढम् इति उच्यते। बाढं सर्वं बाढं। निमज्जनं बहु जले न कर्तव्यं। बाढं सायंकाले सूर्यस्य दर्शनं न कर्तव्यं। बाढं स्त्रीणां मण्डले न गन्तव्यं। बाढं सर्वं बाढं। तदनन्तरं सर्वं विस्मृतं, गुरोरधितं गुरवे निवेदितम्। अनेन प्रकारेण सर्वा विद्या। अधुना अन्तिमः यः वेदः अधुना समाप्तिं भविष्यति, कारणं बहु कालः सञ्जातः। अत्र वेदानां तु बहु प्राचुर्यं वर्तते। एवमेव बहु पञ्चघण्टात्मकः भाषणं कर्तुम् अहं सिद्धोऽस्मि, किन्तु मर्यादा वर्तते। बालाल्पवयस्काः अपि सन्ति। एतदर्थम् अत्र शास्त्रीकक्षायामपि बहवः छात्राः उपविष्टाः सन्ति। ते उत्सुकाः सन्ति। कीदृशाः उत्सुकाः अद्य दरीदृश्यन्ते। अधुना अन्तिमो वेदः अथर्ववेदः, तस्य स्वरूपं किञ्चित् विचार्य भाषणात् मया विरम्यते। अथर्ववेदस्य स्वरूपं यथा: अथर्वणाभिधो वेदो धवलो मर्कटाननः अक्षं सूत्रं च खट्वाङ्गं बिभ्राणो यजनप्रियः। अथर्ववेदः अक्षसूत्रं खट्वाङ्गं बिभ्राणः तादृशो वेदः। एवं मर्कटाननः, तस्य अथर्ववेदस्य आननं मुखं मर्कटाननं वर्तते। एवं धवलः तस्य वेदस्य वर्णः वर्तते। अधुना तस्य वेदस्य 9 शाखा
अथर्वांगीण ऋषि तस्य कर्ता। अथर्ववेदस्य अर्थः कः तर्हि न थर्व इति अथर्व स्थिरीकरणं मनसः यः करोति स एव वेदः अथर्ववेदः। न चञ्चलो भवति, न गतिशीलो भवति, स्थिरो भवति। मनसः स्थिरीकरणं यः करोति तादृशः यः वेदः स वेदः अथर्ववेदो वर्तते। प्रथममन्त्रः कः तर्हि ॐ सन्नो देवी रविष्टय आपो भवन्तु पीतये संजोरभिस्रवन्तु नः। अस्य मन्त्रस्य सामान्य अर्थ निवेदनं कृत्वा विरम्यते भाषणात् मया। तर्हि सन्नो देवी रविष्टय आपो भवन्तु पीतये, शुद्धं जलं कल्याणकारकम् अस्मभ्यं। हे देवी देवता त्वं प्रयच्छ। यज्ञपूतं जलं शुद्धं जलं पानाय अस्मभ्यं त्वं यच्छ। संजोरभिस्रवन्तु नः, तादृशं जलम् अभिस्रवन्तु। पूतं पवित्रं जलमेव जीवनमस्ति। जलं नो चेत् अन्नेन विना तु दिनत्रयं गमिष्यति, किन्तु जलं विना दिनत्रयं न गमिष्यति। अत एव जलजीवनमस्ति, जीवनप्रदाता अयं वेदो वर्तते। अत एव एतादृशम् एव सर्वं प्रतिपाद्य मया विरम्यते। भवद्भिः सर्वैः सावधानतया श्रुतम् एवम् अवसरो मां प्रदत्तः। तदर्थं सर्वेषां प्राचार्याणाम् अध्यापकानां सर्वेषां धन्यवादादिकम् उक्त्वा विरम्यते मया। जयतु संस्कृतं, वदतु संस्कृतं। नमो नमः। ચાલો રાખી તમે વાંધો નહીં, ચાલો ચાલશે. અધુના પ્રશ્નોત્તરકાલः અધુના વિદ્યતે, किंतु प्रश्नोत्तरे तु महान् समय। भाई लाइटो कर दो तो चार, पंखो चालू करो, लाइटो करो। प्रश्नोत्तर काल आगता, लाइटो चालू करो, पंखो चालू करो। प्रश्नोत्तर काल का